श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकीय रामायणम् अयोध्याकाण्डं 12 सर्गः। ततः श्रुत्वा महाराजः कैकेय्या दारुणं वचः चिन्ताम् अभिसमापेदे मुहूर्तं प्रतताप च। किं नु मेऽयं दिवा स्वप्नः चित्तमोहोऽपि वा मम अनुभूतोपसर्गो वा मनसो वाप्युपद्रवः। इति सञ्चित्य तद्राजा नाध्यगच्छत् तदा सुखं प्रतिलभ्य ततः संज्ञां कैकेयी वाक्यतापितः। व्यथितो विक्लवश्चैव व्याघ्रीं दृष्ट्वा यथा मृगः असंवृतायामासीनो जगत्यां दीर्घमुच्छ्वसन्। मण्डले पन्नगोरुद्धो मन्त्रैरिव महाविशः अहोधिगितसामर्षो वाचम् उक्त्वा नराधिपः। मोहमापेदिवान् भूयः शोकोपहत चेतनः चिरेण तु नृपः संज्ञां प्रतिलभ्य सुदुःखितः। कैकेयीम् अब्रवीत् क्रुद्धो निर्दहन्निव तेजसा नृशंसे दुष्टचारित्रे कुलस्यास्य विनाशिनी। किं कृतं तव रामेण पापे पापं मयापि वा सदा ते जननी तुल्यां वृत्तिं वहति राघवः। तस्यैवं त्वमनर्थाय किं निमित्तम् इहोद्यता त्वं मयात्मविनाशाय भवनं स्वं निवेशिता। अविज्ञानान्नृपसुता व्याला तीक्ष्णविषा यथा जीवलोको यदा सर्वो रामस्याह गुणस्तवम्। अपराधं कमुद्दिश्य त्यक्ष्यामीष्टमहं सुतं कौसल्यां च सुमित्रां च त्यजेयम् अपि वा श्रियम्। जीवितं चात्मनो रामं न त्वेव पितृवत्सलं पराभवति मे प्रीतिः दृष्ट्वा तनयम् अग्रजम्। अपश्यतस्तु मे रामं नष्टं भवति चेतनं तिष्ठेल्लोको विना सूर्यं सस्यं वा सलिलं विना। न तु रामं विना देहे तिष्ठेत्तु मम जीवितं तदलं त्यज्यताम् एष निश्चयः पापनिश्चये। अपि ते चरणौ मूर्ध्ना स्पृशाम्येष प्रसीद मे किमर्थं चिन्तितं पापे त्वया परम दारुणम्। अथ जिज्ञाससे मां त्वं भरतस्य प्रिया प्रिये अस्तु यत्तत्त्वया पूर्वं व्याहृतं राघवं प्रति। समे ज्येष्ठसुतः श्रीमान् धर्मज्येष्ठ इतीव मे तत्त्वया प्रियवादिन्या सेवार्थं कथितं भवेत्।
तच्छ्रुत्वा शोकसन्तप्ता सन्तापयसि मां भृशम् आविष्टासि गृहे शून्ये सा त्वं परवशं गता। इक्ष्वाकूणां कुले देवी सम्प्राप्तः सुमहानयम् अनयोनयसम्पन्ने यत्र ते विकृता मतिः। न हि किञ्चिद् युक्तं वा विप्रियं वा पुरा मम अकरोस्त्वं विशालाक्षी तेन न श्रद्दधामि ते। ननु ते राघवस्तुल्यो भरतेन महात्मना बहुशो हि स्म बाले त्वं कथाः कथयसे मम। तस्य धर्मात्मनो देवी वने वासं यशस्विनः कथं रोचयसे भीरु नववर्षाणि पञ्च च। अत्यन्तसुकुमारस्य तस्य धर्मे कृतात्मनः कथं रोचयसे वासम् अरण्ये वृषदारुणे। रोचयस्यभिरामस्य रामस्य शुभलोचने तव शुश्रूषमाणस्य किमर्थं विप्रवासनम्। रामो हि भरताद्भूयः तव शुश्रूषते सदा विशेषं त्वयि तस्मात् तु भरतस्य न लक्षये। शुश्रूषां गौरवं चैव प्रमाणं वचनक्रियां कस्तु भूयस्तरं कुर्यात् अन्यत्र पुरुषर्षभा। बहूनां स्त्रीसहस्राणां बहूनां चोपजीविनां परिवादोपवादो वा राघवेनोपपद्यते। सान्त्वयन् सर्वभूतानि रामः शुद्धेन चेतसा गृह्णाति मनुजव्याघ्रः प्रियैर्विषयवासिनः। सत्येन लोकान् जयति द्विजान्दानेन राघवः कुरुन् शुश्रूषया वीरो धनुषायुधिशास्त्रवान्। सत्यदानं तपस्त्यागो मित्रता शौचमार्जवम् विद्या च गुरुशुश्रूषा ध्रुवाण्येतानि राघवे। तस्मिन्नार्जवसम्पन्ने देवी देवोपमे कथं पापमाशंससे रामे महर्षि समतेजसी। न स्मराम्यप्रियं वाक्यं लोकस्य प्रियवादिनः स कथं त्वत्कृते रामं वक्ष्यामि प्रियमप्रियम्। क्षमा यस्मिंस्तपस्त्यागः सत्यं धर्मः कृतज्ञता अप्यहिंसा च भूतानां तमृते का गतिर्मम। मम वृद्धस्य कैकेयी गतान्तस्य तपस्विनः दीनं लालप्यमानस्य कारुण्यं कर्तुमर्हसि। पृथिव्यां सागरान्तायां यत्किञ्चित् अधिगम्यते तत्सर्वं तव दास्यामि मा च त्वं मन्युमाविश। अञ्जलिं कुर्मि कैकेयी पादौ चापि स्पृशामि ते शरणं भव रामस्य
माधर्मो मामिह स्पृशे इति दुःखाभिसन्तप्तं विलपन्तम् अचेतनं घूर्णमानं महाराजं शोकेन समभिप्लुतं पारं शोकार्णवस्याशु प्रार्थयन्तं पुनः पुनः प्रत्युवाचाथ कैकेयी रौद्रतरं वचः यदि दत्त्वा वरौ राजन् पुनः प्रत्यनुतप्यसे धार्मिकत्वं कथं वीर पृथिव्यां कथयिष्यसि यदा समेता बहवः त्वया राजर्षयः सह कथयिष्यन्ति धर्मज्ञ तत्र किं प्रतिवक्ष्यसि यस्याः प्रसादे जीवामि या च मामभ्यपालय तस्याः कृता मया मिथ्या कैकेय्या इति वक्ष्यसि किल्बिषं त्वं नरेन्द्राणां करिष्यसि नराधिप यो दत्त्वा वरमद्यैव पुनरन्यानि भाषसि शैब्यः शेनकपोतीये स्वमांसं पक्षिणे ददौ अलर्कश्चक्षुषी दत्त्वा जगाम गतिमुत्तमां सागरः समयं कृत्वा न वेलाम् अतिवर्तते समयं मानितं कार्षीः पूर्ववृत्तम् अनुस्मरन् स त्वं धर्मं परित्यज्य रामं राज्येऽभिषिच्य च सह कौसल्यया नित्यं रन्तुमिच्छसि दुर्मते भवत्वधर्मो धर्मो वा सत्यं वा यदि वा नृतं यत्त्वया संश्रुतं मह्यं तस्य नास्ति व्यतिक्रमः अहं हि विषमद्यैव पीत्वा बहुतवाग्रतः पश्यतस्ते मरिष्यामि रामो यद्यभिषिच्यते एकाहम् अपि पश्येयं यद्यहं राममातरम् अञ्जलिं प्रतिगृह्णन्तीं श्रेयो ननु मृतिर्मम भरतेनात्मना चाहं शपेते मनुजाधिप यथा नान्येन तुष्येय मृते रामविवासनात् एतावदुक्त्वा वचनं कैकेयी वीररामः विलपन्तं च राजानं न प्रतिव्याजहार सा श्रुत्वा तु राजा कैकेय्या वाक्यं परम शोभनं रामस्य च वनेवासम् ऐश्वर्यं भरतस्य च नाभ्यभाषत् कैकेयीं मुहूर्तं व्याकुलेन्द्रियः प्रेक्षता निमिषो देवीं प्रियाम् अप्रियवादिनीं तां हि वज्रसमां वाचम् आकर्ण्य हृदया प्रियां दुःखशोकमयीं श्रुत्वा राजान सुखितोऽभवत् सदेव्या व्यवसायं च घोरं च शपथं कृतं ध्यात्वा रामेति निःश्वस्य छिन्नस्तरूरिवापतत् नष्टचित्तो यथोन्मत्तो विपरीतो यथातुरः
हृततेजा यथा सर्पो बभूव जगति पतिः दीनयातुरया वाचा इति होवाच कैकेयीम् अनर्थम् इममर्थाभम् केन त्वम् उपदेशिता भूतोपहतचित्तेव ब्रुवन्ति मां न लज्जसे शीलव्यसनमेतत्ते नाभिजानाम्यहं पुरा बालास्या तत्त्विदानीं ते लक्ष्ये विपरीतवत् कुतो वा ते भयं जातं या त्वमेवं विधं वरम् राष्ट्रे भरतमासीनं वृणीषे राघवं वने विरमयितेन भावेन त्वमेतेनानृतेन च यदि भर्तुः प्रियं कार्यं लोकस्य भरतस्य च नृशंसे पापसङ्कल्पे क्षुद्रे दुष्कृतकारिणि किं नु दुःखमलीकं वा मयि रामे च पश्यसि न कथञ्चिदृते रामात् भरतो राज्यम् आवसेत् रामादपि हितं मन्ये धर्मतो बलवत्तरं कथं द्रक्ष्यामि रामस्य वनं गच्छेति भाषिते मुखवर्णं विवर्णं तु यथैवेन्दुम् उपप्लुतं तां तु मे सुकृतां बुद्धिं सुहृद्भिः सह निश्चितां कथं द्रक्ष्याम्यपावृत्तां परैरिव हतां च मूं किं मां वक्ष्यन्ति राजानो नानादिग्भ्यः समागताः बालो बतायमैक्ष्वाकश्चिरं राज्यं कारयत् यदा हि बहवो वृद्धा गुणवन्तो बहुश्रुताः परिप्रक्ष्यन्ति काकुत्स्थं वक्ष्यामीह कथं तदा कैकेय्या क्लिश्यमानेन पुत्रः प्रव्राजितो मया यदि सत्यं ब्रवीम्येतत् तद् सत्यं भविष्यति किं मां वक्ष्यति कौशल्या राघवे वनमास्थिते किं चैनां प्रतिवक्ष्यामि कृत्वा विप्रियमीदृशं यदा यदा च कौसल्या दासीव च सखीव च भार्यावद्भगिनीव च मातृवच्चोपतिष्ठति सततं प्रियकामा मे प्रियपुत्रा प्रियं वदा न मया सत्कृता देवी सत्कारार्हा कृते तव इदानीं तत्पति मां यन्मया सुकृतिं त्वयि अपथव्यञ्जनोपेतं भुक्तमन्नम् इवातुरं विप्रकारं च रामस्य संप्रयाणं वनस्य च सुमित्रा प्रेक्ष्य वै भीता कथं मे विश्वसिष्यति कृपणं बत वै देहि श्रोष्यति द्वयमप्रियम् मां च पञ्चत्वमापन्नं रामं च वनमाश्रितं वैदेही बत मे प्राणान् शोचन्ति क्षपयिष्यति हीना हिमवतः पार्श्वे
किन्नरेणेव किन्नरी न हि राममहं दृष्ट्वा प्रवसन्तं महावने। चिरं जीवितुमाशंसे रुदन्तीं चापि मैथिलीं सा नूनं विधवा राज्यं सुपुत्रा कारयिष्यसि। सतीं त्वामहमत्यन्तं व्यवस्याम्य सतीं सतीं रूपिणीं विषसंयुक्तां पीत्वेतमदिरां नरः। अनृतैर्बत मां सान्त्वैः सान्त्वयन्ति स्म भाष्यसे गीतशब्देन संरुध्य लुब्धो मृगमिवावधीः। अनार्य इति मामार्याः पुत्रविक्रायकं ध्रुवं विकरिष्यन्ति रथ्यासु सुरापं ब्राह्मणं यथा। अहो दुःखमहो कृच्छ्रं यत्र वाचः क्षमे तव दुःखमेवं विधं प्राप्तं पुरा कृतमिवाशुभम्। चिरं खलु मया पापे त्वं पापेनाभिरक्षिता अज्ञानादुपसम्पन्ना रज्जुरुद्बन्धनी यथा। रममाणस्त्वया सार्धं मृत्युं त्वां नाभिलक्षये बालो रहसि हस्तेन कृष्णसर्पमिवास्पृशम्। तं तु मां जीवलोकोऽयं नूनमाक्रोष्टुमर्हति। मया ह्यपितृकः पुत्रः स महात्मा दुरात्मना। बालिशो बत कामात्मा राजा दशरथो भृशं। स्त्रीकृते यः प्रियं पुत्रं वनं प्रस्थापयिष्यति। वेदैश्च ब्रह्मचर्यैश्च गुरुभिश्चोपकर्षितः भोगकाले महत्कृच्छ्रं पुनरेव प्रपथ्यते। नालं द्वितीयं वचनं पुत्रो मां प्रतिभाषितुं सवनं प्रव्रजेत्युक्तो बाढमित्येव वक्ष्यति। यदि मे राघवः कुर्यात् वनं गच्छेति चोदितः प्रतिकूलं प्रियं मे स्यान् न तु वत्सः करिष्यति। राघवे हि वनं प्राप्ते सर्वलोकस्य धिक्कृतं मृत्युरक्षमणीयं मां नयिष्यति यमक्षयम्। मृते मयि गते रामे वनं मनुजपुङ्गवे इष्टे मम जने शेषे किं पापं प्रतिपत्स्यसे। कौसल्यामां च रामं च पुत्रौ च यदि हास्यति दुःखान्यसहति देवी मामेवानुगमिष्यति। कौसल्यां च सुमित्रां च मां च पुत्रैस्त्रिभिः सह प्रक्षिप्य नरके सा त्वं कैकेयी सुखिता भव। मया रामेण च त्यक्तं शाश्वतं सत्कृतं गुणैः इक्ष्वाकुकुलमक्षोभ्यम् आकुलं पालयिष्यसि। प्रियं चेद् भरतस्यैतत् रामप्रव्राजनं भवेत्। मा स्म मे भरतः कार्षीत् प्रेतकृत्यं गतायुषः।
मृते मयि गते रामे वनं पुरुषपुङ्गवे सेदानीं विधवा राज्यं सपुत्रा कारयिष्यसि त्वं राजपुत्री दैवेन न्यवसो मम वेश्मनि अकीर्तिश्चातुलालोके ध्रुवः परिभवश्च मे सर्वभूतेषु चावज्ञा यथा पापकृतस्तथा कथं रथैर्विभुर्यात्वा गजाश्वैश्च मुहुर्मुहुः पद्भ्यां रामो महारण्ये वत्सो मे विचरिष्यति यस्य चाहारसमये सूदाः कुण्डलधारिणः अहं पूर्वाः पचन्ति स्म प्रसन्नाः पानभोजनं स कथं नु कषायाणि तिक्तानि कटुकानि च भक्षयन् वन्यमाहारं सुतो मे वर्तयिष्यति महार्हवस्त्रसम्बद्धो भूत्वा चिरसुखोचितः काषाय परिधानस्तु कथं रामो भविष्यति कष्येदं दारुणं वाक्यम् एवं विधम् अपीरितं रामस्यारण्यगमनं भरतस्याभिषेचनं धिगस्तु योषितो नाम शठः स्वार्थपरायणा न ब्रवीमि स्त्रियः सर्वा भरतस्यैव मातरम् अनर्थभावेऽर्थपरे नृशंसे ममानुतापाय निवेशितासि किमप्रियं पश्यसि मन्निमित्तं हितानुकारिण्यथवापि रामे अहं पुनर्देवकुमाररूपम् अलङ्कृतं तं सुतमाव्रजन्तं नन्दामि पश्यन्निव दर्शनेन भवामि दृष्ट्वैव पुनर्युवेव विना हि सूर्येण भवेत् प्रवृत्तिः अवर्षता वज्रधरेण वापि रामं तु गच्छन्तमितः समीक्ष्य जीवेन्न कश्चित्त्विति चेतना मे विनाशकामाम् अहिताम् अमित्राम् अवासयं मृत्युमिवात्मनस्त्वां चिरं बताङ्केन धृतासि सर्पी महाविषातेन हतोऽस्मि मोहात् मया च रामेण सलक्ष्मणेन प्रशास्तु हीनो भरतस्त्वया सह पुरं च राष्ट्रं च निहत्य बान्धवान् ममाहितानां च भवाभिहर्षिणी नृशंसवृत्ते व्यसनप्रहारिणी प्रसह्य वाक्यं यदिहाद्य भाषसे न नाम ते तेन मुखात् पतन्त्यधो
विशीर्यमाणा दशनाः सहस्रधा न किञ्चिदाहितमप्रियं वचो न वेत्ति रामः परुषाणि भाषितुं कथं तु रामे ह्यभिरामवादिनी ब्रवीषि दोषान् गुणनीत्यसम्मते प्रताम्य वा प्रज्वल वा प्रणश्य वा सहस्रशो वा स्फुटितां महीं व्रज न ते करिष्यामि वचः सुदारुणम् ममाहितं केकयराजपांसने शूरोपमां नित्यमसत्प्रियं वदां प्रदुष्टभावां स्वकुलोपघातिनीं न जीवितुं त्वां विषहे मनोरमां दिदाक्षमाणां हृदयं सबन्धनम् न जीवितं मेऽस्ति कुतः पुनः सुखं विनात्मजेनात्मवतां कुतो रतिः ममाहितं देवि न कर्तुमर्हसि स्पृशामि पादावपि ते प्रसीद मे स भूमिपालो विलपन्ननाथवत् स्त्रिया गृहीतो हृदयेति मात्रया पपात देव्या शरणौ प्रसारिता भाव सम्प्राप्य यथा तुरस्तथा। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 12 सर्गः।